तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शुद्धोदकस्नानं समर्पयामि अथ शर्करा स्नानम्। ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमाङ्गदाभ्यः। शर्करा स्नानं समर्पयामि अथ शुद्धोदकस्नानम्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शुद्धोदकस्नानं समर्पयामि अथ फलस्नानम्। ॐ याः फलिनीर्जा अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः। अथ गन्धोदकस्नानम्। गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्। अथ पुष्पस्नानम्। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति। अथ हिरण्योदकस्नानम्। तत्सुवर्णगुं हिरण्यमभवत्। तत्सुवर्णस्य हिरण्यस्य जन्म य एव गुं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति। अथ भस्मोदकस्नानम्। ॐ मानस्तोकेतनये मान आजुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो बधीर्हविष्मन्तो नमसा विधेमते। अथ दूर्वोदकस्नानम्। काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परी एमानो दूर्वे प्रतनुसहस्रेण शतेन च। अथ शुद्धोदकस्नानम्। ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।